ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराणम प्रथम स्कंदः अथ प्रथमोऽध्यायः जन्मादस्य यतोऽन्वयादितरतस् चार्थे स्वभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्नाश्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किम्बापरैरीश्वरः सद्योरिद्यवरुध्यतेऽत्र कृतिभिः शुश्रूर्षुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रव्यसंयुतम् पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत त एकदा तु मुनयः प्रातर्हूत हुताग्नयः सत्कृतं सूतमासीनं प्रपक्षु रिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यात्यान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः वेत्थ त्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरुवो गुज्यमप्युत तत्र तत्राञ्जसाहुष्मन् भवता यद्विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्नः संसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनः मन्दः सुमन्दमतयो मन्दभाग्यः ह्युपाद्रतः भूरिणि भूरिकर्माणि श्रोतव्यानि विभागसः अतः साधोत्र यत्सारं सुमुद्धृत्य मनीषया ब्रूहि नः श्रद्धधानानां येनात्मा संप्रसीदति सूत जानासि भद्रं ते भगवान् सात्वताङ्पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणाना महर्ष्यङ्ग्यानुवर्णितुं यस्यावतारभूतानां क्षेमाय च भवाय च आपन्नः संस्थितिं घोरां यन्नाम विवसो गृणन् ततः सद्यो विमुच्येत यद्विभेति स्वयं भयं यत्पादसंशयः सूत मुनयः प्रशमायनः सद्य पुनस्त्यप्यशिष्टः साधुर्नाप्यो न सुवया को वा भगवतस्तस्य पुण्यश्लोकेऽद्यकर्मणः शुद्धिकामो न शृणुयाद् यशः कलिमलापहं तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्धधानानां लीलया दधतः कलः अथाख्याहि हरिर्धीम्ना नवतारकतः शुभः लीला विदधतः शैर मिश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे याच्छृण्वतां रसज्ञानं स्वादु स्वादु पदे पदे कृतवान् कील वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः
त्वं नः संदर्शितो धात्रा दुस्तरं निस्तितिर्सतां कलिं सत्वहरं पुंसां कर्णधार इवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्वणि स्वां काष्ठा मधुनोपेते धर्मः कं शरणं गतः। इति श्रीमद्भागवते श्रीमहापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे नैमिषयोप्याख्याने प्रथमोऽध्यायः।